श्रीमत् वाल्मीकिरामायणं युद्धकाण्डं सप्तपञ्चाशः सर्गः। अकम्पनवदं श्रुत्वा क्रुद्धो वै राक्षसेश्वरः किञ्चिद्दीनमुखश्चापि सचिवांस्तानुदैक्षत। स तु ध्यात्वा मुहूर्तं तु मन्त्रिभिः संविचार्य च ततस्तु रावणः पूर्वदिवसे राक्षसाधिपः पुरीं पर्ययौ लङ्कां सर्वान् गुल्मान् अवेक्षितुं तां राक्षसगणैर्गुप्तां गुल्मैर्बहुभिरावृतां ददर्श नगरीं राजा पताकाध्वजमालिनीं रुद्धां तु नगरीं दृष्ट्वा रावणो राक्षसेश्वरः उवाचात्महितं काले प्रहस्तं युद्धकोविदं पुरस्योपनिविष्टस्य सहसा पीडितस्य नान्ययुद्धात् प्रपश्यामि मोक्षं युद्धविशारदाः अहं वा कुम्भकर्णो वा त्वं वा सेनापतिर्मम इन्द्रजिद्वा निकुम्भो वा वहेयुर्भारमीदृशं सत्त्वं बलमतः शीघ्रम् आदाय परिगृह्य च निजयायाभिनिर्याहि यत्र सर्वेव नौकसः निर्यानादेव तूर्णं च चलिता हरिवाहिनी निर्दतां राक्षसेन्द्राणां श्रुत्वा नादं द्रविष्यति चपलाह्य विनाथाश्च चलच्चित्ताश्च वानराः न सहिष्यन्ति ते नादं सिंहनादमिव द्वीपाः विद्रुते च बले तस्मिन् रामः सौमित्रिणा सह अवशस्तु निरालम्बः प्रहस्तवशमेष्यति आपत्संशयिता श्रेयो नात्र निःसंशयीकृता प्रतिलोमानुलोमं वा यत्तुं नो मन्यसेहितं रावणेनैव सुमुक्तस्तु प्रहस्तो वाहिनीपतिः राक्षसेन्द्रमुखाचेदम् असुरेन्द्रमिवोषणाम् राजन्मन्त्रितपूर्वं नः कुशलैः सह मन्त्रिभिः विवादश्चापि नो वृद्धः समवेक्ष्य परस्परं प्रदानेन तु सीताया श्रेयो व्यवसितं मया अप्रदाने पुनर्युद्धं दृष्टमेव तथैव च सोऽहं दानैश्च मानैश्च सततं पूजितस्त्वया सान्त्वैश्च विविधैः काले किन्न कुर्यां हितं तव न हि मे जीवितं रक्ष्यं पुत्रदारधनानि च त्वं पश्य मां जुहूषन्तं त्वदर्थे जीवितं युधि एवमुक्त्वा तु भर्तारं रावणं वाहिनीपतिः उवाचेदं बलाध्यक्षान् प्रहस्तः पुरतस्थितान् समानयत मे शीघ्रं राक्षसानां महाबलम् मद्बाणानां तु वेगेन हतानां तु रणाजिरे अद्य तृप्यन्तु मां सादाः पक्षिणः काननौकसः तस्य तद्वचनं श्रुत्वा बलाध्यक्षा महाबलाः बलमुद्योजयामासुस्तस्मिन् राक्षसमन्दिरे सा बभूव मुहूर्तेन भीमै नानाविधायुधैः लङ्का राक्षसवीरैस्तैर्गजैरिव समाकुला उताशनं तर्पयतां ब्राह्मणांश तमस्यताम् आज्य गच्छ प्रतिवः सुरभिर्मारुतो ववौ स्रजश्च विविधाकारा जग्रुहुस्त्वमिमन्त्रिताः हुस्त्वपि मन्त्रिताः सङ्गामसज्जा संहृष्टा धारयन् राक्षसास्तदा
सधनुष्काक क्वचिनो कवचिनो सधनुष्का कवचिनो वेगदुत्सृज्य राक्षसा रावणं प्रेक्ष्य राजानं प्रहस्तं पर्यवारयन् अतामन्त्र्यतु राजानं वीरीमाहत्य भैरवाम् आरुरोहरथं युक्तः प्रहस्तसञ्जकल्पितं हयैर्महाजवैर्युक्तं सम्यक् सूतं सुसंयतं महाजलधनिर्घोषं साक्षात् चन्द्रार्कभास्वरम् उरगध्वज दुर्दर्शं सुवरूतं स्वपस्करम् सुवर्णजालसंयुक्तं प्रहसन्तमिव श्रिया ततस्थं रथमास्थाय रावणार्पितशासनः लङ्काया निर्ययौ तूर्णं बलेन महता वृतः ततो धुन्दुभिनिर्घोषः पर्जन्यनिनदोपमः वादित्राणां च निनदः पूरयन्निव मेदिनीं शुश्रुवे शङ्खशद्वश्च प्रयाते वाहिनीपतौ निनदन्तस्वरान् घोरान् राक्षसा जग्मुरग्रतः भीमरूपा महाकाय प्रहस्तस्य पुरःसराः नरान्तक कुम्भहनुर्महानादः समुन्नतः प्रहस्तसचिवायेते निर्ययुः परिवार्यतं व्यूढेनैव सृगोरेण सुगोरेण पूर्वद्वारस्य पूर्वद्वारस्य निर्ययौ गजयूत विना निकाशेन बलेन महता वृतः सागर प्रतिमै प्रतिमौघेन वृतस्ने वितस्तेन बलेन सह प्रहस्तो निर्ययौ क्रुद्धः कालान्तकययोपमः तस्य निर्यानघोषेण राक्षसानां च नर्दतां लङ्कायां सर्वभूतानि विनेदुर्विकृतैः विकृतैस्वरैः व्यभ्रमाकाशमाविश्य मांसशोणित भोजनाः मण्डलान्यपसव्यानि खगाश्चक्रूरथं प्रति वमन्ति पावकज्वाला शिवा घोरावशिरे अन्तरिक्षात्पपातोल्का वायुश्च परुषं ववौ अन्योन्यमभिव संरब्धा ग्रहाश्च न च काशिरे मेघाश्च करनिर्घोषा रथस्योपरि रक्षसः बभर्षु रुधिरं चास्य शिशिप्चुश्च पुरःसरान् केतुर्मूर्धनि गृध्रस्तु विलीनो दक्षिणामुखः नदन्तु भयतः पार्श्वं समग्रं श्रियमाहरत सारथेर्बहुशास्त्राश्च छात्र सङ्ग्राममनिवर्तिनः प्रतोदो न्यपतदस्तात् सूतस्य हयसादिनः निर्यानश्रीश्च या च स्याद्भास्वरा च सुदुर्लभाम् साननाशाद् मुहूर्तेन समेच स्खलिता हयाः प्रहस्तं तं हि निर्यान्तं प्रख्यातगुणपौरुषं युधिनानाप्रहरणा कपिसेनाभ्यवर्तत अथ घोषसुतुमुलो हरीणां समजायत वृक्षानारुजतां चैव गुर्वीर्वै गृह्णतां शिलाः नदतां राक्षसानां च वानराणां च गर्जताम् उभे प्रमुदिते सैन्ये रक्षो गणवनौकसां वेगितानां समर्थानाम् अन्योन्यवदकाङ्क्षिणां परस्परं चाह्वयतां निनादः श्रूयते महान्
ततः प्रहस्तः कपिराजवाहिनीमाभिप्रतस्ते विजयाय दुर्मतिः विवृद्ध वेगश्च विवेशितां च मुं यथा मुमुषु शलभो विभावसुम् इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये युद्धकाण्डे सप्तपञ्चाशः सर्गः।